श्रीमते रामानुजाय नमः। श्रीमते निगमान्तमहादेशिकाय नमः। श्रीवरदराजस्तवम् उद्घाट्य योगकलया हृदयाब्जकोशं दन्नेश्चिरादपि यथारुचि गुह्यमानः यः प्रस्फुरत्यविरतं परिपूर्णरूपः श्रेयः समे दिशतु शाश्वतिकं मुकुन्दः जातो न वेत्ति भगवन्न जनिष्यमानः पारम्परं परमपुरुष ते महिम्नः तस्य स्तुतौ तव तरङ्गित साहसिक्यः किं मादृशो बुधजनस्य भवेन्न हास्यः मन्ये निजस्खलन दोषमवर्जनीयम् अन्यस्य मूर्ध्नि विनिवेश्य बहिर्बुभूषुः आविश्य देवरसनानि महाकवीनां देवी गिरामपि तव स्तवमातनोति नेतस्तथापि तव निर्मल लोकसेव्यां मूर्तिं मदावल महीधर रत्नभूषां वैकुण्ठवर्णयितुमस्मि धृताभिलाषः त्वन्नामरूपगुणाचिन्तनलाभलोभात् मन्ये सृजन्वित विनुतिं कविपुङ्गवास्ते तेभ्यो रमारमण मादृश एव धन्यः त्वद्वर्णने धृतरसः कवितातिमान्दात् यस्तत्तदङ्ग चिरचिन्तन भाग्यमेति काञ्ची महार्गमनि काञ्चन धामचित्रा विश्वम्बरा विबुधनाथ विभूषयन्ति बाधा गजान्द्रशिखरे तव भक्तचिन्ता रत्नेन राजतितरां शुभविग्रहेण अस्यां भवन्तमभितः स्थितदुग्धसिन्धौ मध्ये त्रयीमयमहारविमण्डलस्य पश्यन्नदः कृतचतुर्मुखविष्टपायां धामत्रयेऽपि कुतुकं विजहाति विद्वान् अस्याममेयगुणपुर्यपराजितायाम् अश्वत्थवर्यजुषि दिव्यसरसमीपे मध्ये हिरण्यमयगृहं महिषीयुतं त्वां दृष्ट्वा जनो न पुनरेति भवान्तरार्तिं सम्प्राप्य दुग्धतटिनी विरजां विशुद्धा सन्तो भवद्भजनधां पदपागदास्ते त्वत्पादतोयुत तुलसी कुसुमेषु लग्रं गन्धं रसं च गरुडध्वज ते लभन्ते सौवर्णसालवलयान् समुन प्रविश्य कोशानिव त्रिदशनायक कोऽपि धन्यः आनन्दवल्लयुदित दिव्यफलानुरूपं रूपं त्वदीयमवलोकयतेऽभिरूपं मातङ्गशलमणिशृङ्गमहाविमान सोपानपर्वचतुरुत्तरविंशतिर्या त्वामेव तत्त्वविततिं पुरुषो विलङ्घ्य पश्यन् भवन्तमुपयाति भवाब्धिपारम् नापारिलब्धुमरविन्दु भुवापि साक्षात् यं पूर्वमीश्वर विना ह्ययमेध पुण्यम् अन्यैरणाप्य सकतं तव पुण्यकोटिं प्राप्य स्वदाकृति विलोकनजः प्रमोदः प्रत्युङ्गमुखं तव गजाचलराजरूपं प्रत्युङ्गमुखाश्चिरतरं नयनैर्निपीय अस्थानमाप्तवचसामवितर्कनीयम् आश्चर्यमेतदिति निश्चयमावहन्ते यस्मिन् जहात्यसि योक्तिरलङ्कृतित्वं न्यूनोपमात्वमुपमा समुपैति सर्वा सूक्ष्मस्वभावकलनापि च पृथक्या त्वद्वर्णयामि भवतः कथमाभिरूपं लक्ष्म्याः प्रियोऽसि रतिकेलिकृतपितासि विश्वैकमोहनरसस्य च देवतासि आवासभूमिरसि सर्वगुणोत्तमानां वैकुण्ठवर्णयतु कस्तव रूपरेखां सर्वोत्तरोऽसि सकलत्रिदाश्रयोऽसि ज्योतिष्घटितचक्रपरिष्कृतोऽसि शृङ्गारशेवदिरसि द्विपशैलमौले कल्याणरूपेति कस्त्वयि चित्रवादः अंगानि ते निखिललोकविलोचनानां सम्भावनीयगुणं संसरणानि सत्यं येष्वेकमाप्य च न पुराधिगतं स्मरन्ति वाञ्छन्ति नान्यदपि लब्धुमदो विहाय एकत्र मन्मथ जीजनदिन्दिरायां पूर्वं भवानिति बुधाः किमपूर्वमाहुः अद्यापि तं न जनयस्य रविन्दनाभ कासु प्रसन्नमधुरस्मितकामिनीषु निक्षिप्य ह्यत्वयि पुनर्लभते न कोऽपि निर्यात इत्यधिपन त्वयि चित्रमेतत् ह्यत्वा हठान् मृगदृशां हृदयानि यस्त्वम्
एवं निलीय किल तिष्ठसि शैलशृङ्गे मोहं जगत्त्रयभुवापनेतुमेतत् आदाय रूपमखिलेश्वर देहभाजां निस्सीमकान्तिरसनीरदिनामुनैव मोहं विवर्धयसि मुग्धविलोचनानाम् उच्छेदमेकविषयात् कथयन्ति बोधात् मोहस्य ये खलु कथं न मृषावदास्ते लावण्यमीश तव यन्नय नैर्निपीय तत्रैव मोहमधिकं ददते तरुण्यः शुभ्रां शुवक्त्र शुभगोचरलाभदोषात् सम्प्रस्थितो मृगदृशां नयनाम्बुजौगः त्वद्भासिरत्यत निपत्य बिभर्तिमोहं प्रायः फलन्ति विफलन्ति च दैवचिन्ताः यत्प्राणसंयमजुषां यमिनां मनांसि मूर्तिं विशन्ति तव माधव कुम्भकेन प्रत्यङ्गमूर्च्छदति वेलमहाप्रवाह लावण्यसिन्धुतरणाय ददित्यवैमि लावण्यसागरभुवि प्रणयं विशेषात् दुग्धाम्बुराशिदुहितुस्तव तर्कयामि यत्यां बिभर्षि वपुषा निखिलेन लक्ष्मीम् अन्यां तु केवलमदोक्षज वक्षसैव सारस्वतं वदन पद्मभुवं प्रवाहं त्रैस्त्रोतसं च तव पादभुवं निरीक्ष्य सर्वप्रतीकनिरकरात् प्रवहन्त्यजस्रम् ईर्ष्यावतीशयमुना किमुकाय कान्तिः आपूरि तत्रिभुवनोदरमंशु जालं मन्ये महेन्द्रमणिबृन्दमनोहरं ते त्वद्रागदीपितहृदां त्वरितं वधूनां प्राप्ते सरित्सहचरं प्रलये विवृद्धं युक्त्यागमेन च भवान् शशिवर्ण एव निष्कृष्टसत्त्वगुणमात्रविवृतमूर्तिः दत्ते कृताम्बरतस्त्विषमैन्द्रनीलं शुभ्रोऽपि साम्बुरसितः खलु दृश्यतेऽब्धः सर्वातिशायि सहसद्युतिभूषितस्य विश्वैकनायकविभूषणधारणं ते आबद्धसौख्यदमपारसुखाम्बुराशेः वीक्षे तवैव विषयादिकुतूहलेन मध्ये स्फुरन्मकरतोरण मण्डलस्य चामेकराभरणभूषित सर्वगात्रः आदित्यबिम्बगतमाप्रपदात् सुवर्णं भासा भवाननुकरोति भवन्तमेव सेवारसागत सुराद्यनुबिम्बदृश्यं भूषामणिप्रकरदर्शित सर्ववर्णं त्वां विश्वरूपवपुषेव जनं समस्तं पश्यामि नागगिरिनाथ कृतातयन्तं शृङ्गी सुवर्णरुचिपिञ्जरितैकभाग न्यङ्गेषु देव तव भूषणमौक्तिकानि प्रत्यक्षयन्ति भवतः प्रतिरोमकूपः विश्रान्तसान्द्रजगदण्डसहस्रशोभाम् आबद्धपङ्कतिमहितानि तव त्रिधामन् विघ्नानि हरिशकलानि विभूषणेषु सम्मोहनानि सरसीरुहलोचनानां मन्त्राक्षराणि कलये मकरध्वजस्य आपादमौलिविधृतेषु विभान्ति देव स्थूलेन्द्रनीलमनयो मणिभूषणेषु रागादुपेत्य तव सुन्दर तत्तदृङ्गे लग्नानि लोकसदृशामिव लोचनानि त्वां च मुक्तिदजनास्तरणिं सकायं बिन्दुं किलेति तव भूषणपद्मरागाः शङ्के चिरं जनदृशः स्वकरैः क्षिपन्ति तन्मात्रतोऽपि तव मुक्तिदतामबुद्ध्वा पादादूपेन्द्र सुकुमारतमाविमौते भूषाभरा दरुणि मानमिवोद्वमन्तौ इत्थं किमस्ति सुकुमारमितीव बोद्धुं लोकत्रयेऽपि च करैः स्पृशत प्रदातान् मूर्तिं प्रसादयति ते चरणांशु पुञ्च तां जैमिनिमि कथमधीश निराकरोतु सर्वत्र योकमुपपादयतारुणिं नः तेनारुणादिकर्णैः मुनिसभग्रह अन्तस्तमांसि यमिनामपसारयन्ति हत्पङ्कजान्यपि च नाथ विकासयन्ति भक्तप्रवेकभववारिनिधेस्तरण्योः त्वत्पादयोर्जयति कापि मयूकमाला मुष्णत्प्रभातसमयेषु मुरान्तकारिन् अग्रिद्वया श्रियमहस्करत स्करस्ते यत्प्राप्यते न करभङ्गममुष्य बाल मित्रत्वमेव मिषति ध्रुवमन्न हेतुः अङ्घ्रिद्वयस्य तव सन्ततमन्तरङ्गम् अम्बोज वर्गमिह योजयति श्रिया यत् उत्कोचदानमिदमुष्णकरस्य बाल्यात् तत्कान्तिरत्नचयचोरण तत्परस्य भानुर्निशाशु भवदङ्घ्रिमयूकशोभा लोभात् प्रताप्य किरणोत्करमाप्नप्रभातं तत्रोद्धृते हुतवहाक्षणलुप्तरागे तापं भजत्यनुदिनं सहि मन्दतातः तौल्यं वदन्तु कवयस्तरुपल्लवानां मुग्धास्त्वदीयचरणेन मुकुन्द किं तैः तान्येव तत्तदरोष्टमिषात् तदानीं कम्पं भजन्ति कथयन्ति किलात्मनैच्छम्
पद्मोपमात् पदयुगात्तव रत्नगर्भा जातेति पद्मसदृशा कृतिमाहुरेण कार्यं हि कारणगुणानतिवर्ति लोके पतङ्गपतिवाह विलोकयामः कल्याणशालि कमलाकरलालनीयम् आसेवकश्रुतिमनोहरनादिहंसम् आमोदमेदुरमरुन्नमितालिकान्तं शङ्के तवेश्वरपदं शतपत्रमेव स्पर्शं ययोः समधिगम्य झटित्यहल्या देवी च भूरभवदुञ्जित सर्वपङ्का ताभ्यां घटेत समता भवत पदाभ्याम् आजन्म पङ्कवसतेः कथमम्बुजस्य मातङ्गशैलमणिशेखर ते पदाभ्यां मोहेन साम्यमनुचिन्त्य कृतापराधं शङ्के सरोजमनयोरुभयोरुपेत्य रेखाचलेन सततं विददाति सेवां लेखादिनाथवनपल्लव धैर्यचोरे रेखामयं पदतले कमलं यदेतत्तत्रैव विश्वमजुषोच्युतरागलक्ष्म्याः क्रीडानिशान्तकमलं तदिति प्रतीमः यस्याः स्वमूर्त्यनुगुणा कृतिशक्तियुक्तः पादाम्बुजद्वयमिषात् कमटादिराजः मूले वसत्युचितमेव निगदत्यते सा मूर्तिर्महापुरुष ते किल लोकरूपा किं द्वादशात्मनि रवौ भगवन्तृतेशः चन्द्रस्ततोऽध्यधिकतामधिगन्तुमेव ये ते तवेह तशभान्ति पदाङ्गुलीश स्वात्मान इत्यजनिचित्त दुर्गर्णवेभ्यः भासा पदं तव रमाधिपभूषयन्ति संसेवकां च विबुधान्तपरितोषयन्ति नातक्षिपन्ति च तमांसि न केन्दवस्ते संशोषयन्त्यपि तु भक्त भवाम्बुराशिं गङ्गाचलेन तव निःसृतमूर्ध्वगाण्ड सङ्घट्टनात्पद नकाग्रमयूकलेशम् आलोक्य नूनममराः पतितं पयोधौ आमत्यतं जगृहुरीश तदिन्दुरूपं पादानमत्सुरशिरोमणि पद्मरागान् सद्यस्फुरत्सहजरुक्प्रकराङ्क्रराग्रैः मुक्तामयान् विदधतां प्रकटं मुरारे जैवा तृकत्वमुचितं ननु ते नकानां यते पदाम्बुरुहमम्बुरुहास नेड्यं धन्याः प्रपद्य सकृदीश भवन्ति मुक्ताः नित्यं तदेव भजतामतिमुक्तलक्ष्मीं युक्तैव दिव्यमणिनूपुर मौक्तिकानां नाथ तदङ्घ्रिनखधावनतोयलग्राः तत्कान्तिलेशकनिका जलधिं प्रविष्टाः ता एव तस्य मतनेन घनीभवन्त्यो नूनं समुद्रनवनीतपदं प्रपन्नाः सव्यापसव्यशरमोक्षकृतीक्षुधन्वा जङ्गे तव स्वशरदि इति सन्दिहानः आलोकतेङ्घ्रिकटकोद्गतच्छलेन न्यस्याभितो निजशरान्ननुरूपभावं जानद्वयं तव जगत्त्रयनाथमग्ने मारिष्यकेलिमणिदर्पणतामुपेतम् आलोकयन्यदवदातमनुज्ञवृत्तं रूपं निजं कलयते विपरीतमेषः उरोः किमन्यदयतामुपमानभावं वामस्य दक्षिणममुष्य च तं विहाय रम्बादयः सदृश इत्युचितं किमेतत् यस्योर्वशी सुभगसापि विभूतिलोषः नाथ त्वया परिहितं वरवर्णिनीनां रागस्य यद्वसनमास्पसतां बिभर्ति सौन्दर्यसारनिलयेन कटीतटेन तस्येष किं नु महिमा परिशीलनस्य सम्प्राप्य सारसनमध्य तलोदयाद्रिं मध्याम्बरं मसृणयन्नरुणैर्मयूकैः संवीक्षिते सुकृति बिर्मणिरेशपूषा संसाररात्रिपरतिं गतवद्भिरेव नाभेरभूत्तव चतुर्भुजनान्तरिक्षं यन्नाभिरेव यदुनेतरियं ततोऽभूत् नाभ्या इति श्रुतिविपर्ययगे विभक्ति तां जैमिनेरनुससार पशोश्च सूत्रम् आरोपमध्यवसितं च विना तवास्यां नाभौ सरः पदमुपैतु कथं न वृत्तिं साक्षादयं सरसिजस्य समुद्रशायिन् उत्पत्तिभूरितिः नायकनायमोह कल्पान्तरेषु विततिं कमलासनानां भूयोऽपि कर्तुमिव भूरिरजो ददानां नाभिह्यदे समुदितं नलिनं तवैतत् भूयात् सदैव मम भूतिकरं मुरारे उल्लासयत् यदुरबन्ध निबद्ध दिव्य शोणाश्मरश्मि
कलिकावलिरच्युतैषा आगाम्यनेकशतकल्पविधातृगर्भ नाभ्युद्गताम्बुरुह कुड्मलपङ्कितोभाम् ऊर्ध्वं विरिञ्चि भवनात्तव नाभिपञ्चात् रोमावली पदजुषस्तमस परस्तात् मुक्तौघमण्डितमुरस्थल मुन्मयूकं पश्यामि देव परमं पदमेव साक्षात् सालैरुदंशु च यरत्न ललन्ति काकैः स्फीतोल्लसत् कुसुमया वनमालया च विभ्राजते विपुलमेतदुरस्वदीयम् अन्तःपुरं जलधिराजकुमारिकायाः प्रालम्बिकामुपगतास्तव पद्मरागाः प्रत्यग्र घर्मकरमण्डलनिर्विशेषाः पर्यङ्कके वरदवक्षसि भान्ति लक्ष्म्याः क्रीडोपबर्ह तिलका इव पार्श्वभाजः अस्तु त्रयी मयतनुस्तव लक्ष्मणाली रत्नैस्थिरक्रियतः एव तथापि भानुः सोढः सताम्बत निशान्तमुपागतानाम् एवं तिरस्कृति कृदीश्वर कः सुवृत्तैः नष्टेऽपि भस्मनि वने गिरिशनेन दग्धं श्रीणां ह्यधीशमदनं प्रतिबोधयन्तः भस्मोच्चये कृतकच प्रतिबोधनं तं शुक्रं जयन्तु न कथं तव हारताराः उत्प्रेक्षयत्यदि भुजान्तरमुल्लसन्ति पार्श्वद्वये परमपुरुषहारमाला तत्राप्यकान्ते सरितस्तरलैः प्रणुन्ना ऊर्म्युत्करैरुभयतः स्थितफेन पङ्क्तिं त्वां सर्वभूतमयमाश्रित सर्ववर्णं युद्वैजयन्त्युपगताच्युत सर्वगन्धं तेनैव किं त्रिभुवनैकमहावदान्य सारूप्यमावहति ते सकलाभिनन्दं ताराभिरामपरिणाहल सत्सिदाभ्रं तापि च मे च कुमुरः शरदन्तरीक्षं प्राप्यैव देव तव कौस्तुभपूर्णचन्द्रः पूर्णां बिभर्ति पुरुषोत्तमकान्तिरेकां नाभि सरोजकिरणौ मणिराजभाभिः आत्मप्रमाभिरपि संबलितं विभाति श्रीवत्सविग्रहजुषः प्रकृते स्वदीयं वच्च परीतमिव सत्वरजस्तमोभिः वक्षःस्थलं वरदनन्दनमाश्रितस्ते येषां विभाति हरिचन्दन एष मध्ये एते चतुर्भुजभुजास्तव तस्य शाखाः शङ्के कराब्जदल कोमलिताग्रभागाः जात्यैव यद्वरद पल्लवराग एष यल्लाल्यते च भवता कटके निवेश्य मन्ये मणिस्तदुपगम्य मदान्तभावं साक्षादयं सवितुरेव करोत्यवज्ञाम् येन्द्रोपल प्रभममदो भुजदण्डनालाम् एकत्र चक्रम परत्र च शङ्खहंसं दृष्ट्वा कथं न कलयेमहि कान्तिसिन्धोः उत्फुल्लपद्मयुगमूर्ध्वकरद्वयं ते चन्द्रार्कचारुत शङ्करताङ्गशोभा सम्भाव्य रात्रिदिवसात्मक पार्श्वयुग्मं नक्षत्रदृश्य नवमौक्तिकहारिरूपं मन्ये महापुरुषरूपधरं भवन्तं संवर्तजुम्बितविकर्तन दुर्निरीक्षं पश्यामि दक्षिणकरे तव चक्रराजं दैत्योगसिन्धुपतिमन्त महाचलस्य बाहोः प्रतापगनाम्नि त्वमिवोद्गतं ते आवातिदेव विधृतस्तव सव्यपानौ अन्तर्बहिश्च शुचिरच्युत पाञ्चजन्यः अन्तेव सन्निवगलस्य गुरोर्गभीर द्वानक्रियोपनिषदध्ययनार्थमेषः कौमोदकी स्फुरति ते करपल्लभाग्रे वैरिञ्च वाक्यविकृतेव सरस्वती सा त्रिस्त्रोतस्तव पदाम्बज भुवो विशेषम् आकाङ्क्ष पाणिकमलात्तव निस्सरन्ति हस्ते विराजति तवाभयमुद्रितेऽस्मिन् अव्याजकोमलरुचिप्रकाभिरामे वज्रोर्मिकां शुनिकरः कमलादिराज्यः पट्टाभिषेकसलिलौघ इवावदातः नामैव ते वरद वाञ्छितदातृभावं व्याख्यात्यतो नवहसे वरदानमुद्रा न ह्यागमोदितरसः श्रुतिसिद्धमर्थं लिङ्गेन बोध्य मुररीकुरुते विपञ्चित् आभाति मौक्तिकगुणग्रथितैरनल्पैः नीलोत्पलैर्वलयितस्तव नाथकण्ठः संवर्तमेघवसतिं ध्वननैस्तदन्तः निश्चिन्त्य तन्निकटगौरिव मेघडिम्बैः यद्ब्रह्मश्च जनिभुः प्रियमिन्दिरायाः
शब्दमोषधिपतौ च सकर्णिकं च एतैर्गुणैर्गुणनिधे कथमस्त्वदीयं वक्त्रं मनोज्ञमवगच्छतु नारविन्दं वक्त्रेण ते यदभिभूतमभूत्सरोजं तत्राभिभूतमिति शब्दमवाप्य नूनं शब्दच्छलदपनिनेषु जनापवादं नाभेरभूत्तव रमाधिप विश्रुतायाः उन्मीलयन् कुमुदमुज्ज्वल यङ्गिरीशम् उन्मूलयन् विषमवाह भवाभितापम् उद्दीपयन् वरवधू जनतानुरागम् उद्योतते वरदते वदनामृतांशुः पक्षद्वयक्रशिमपोष विभाव्यमान चन्द्रायणव्रतनिषेवन एव नित्यं कुर्वन् प्रदक्षिणमुपेन्द्रसुरालयं ते लिप्सुर्मुखाब्जरुचिमेष तपस्यतीन्दुः नात्वदीयमकलङ्किमं मुकेन्दुम् आपीय तृत्यति सदा वसुधा यतस्ते तेनैव किं नवसुधारसगोचरोऽभूत् इन्दुः कलङ्कमलिनीकृतमध्यभागः आश्रित्य नूनममृतद्युतः पदं ते देहक्षये विद्रुत दिव्यपदाभिमुख्याः लावण्यपुण्यनिचयं सुखदित्वदास्ये विन्यस्य यान्ति मिहिरं प्रतिमासभिन्नाः त्वद्वक्त्र साम्यमयमम्बुज कोशमुद्रा भुङ्गाथ तत्सुषममित्रकरोपकृप्याः लद्वापि पर्वणि विदुः क्रमहीयमानः शंसत्यनीत्युपचितां श्रियमाशुनाशं दृग्भ्यां मुकुन्दमृगलोचनकोमलाभ्यां जातादिकद्युति विलोक्य तवाननाब्जां मन्ये स्वमण्डलमितोऽप्यधिकं विदित्सुः तस्मिन् बिभर्ति मृगमेव जडसितांशुः मालिन्यमब्जशशिनोर्मधुलिङ्कलङ्कौ दत्तो मुखे तु तव दुक्तिलकात्मनाभां दोषावितः क्वचन मेलनतो गुणत्वं वक्तुर्यतेश वचसि भ्रमविप्रलम्भौ आमोदकान्तिबृदहर्निशमेकरूपम् आसेवितं द्विजगणैर्दिविषद्गणैश्च अङ्कादिरूढसहजश्रीमुखं त्वदीयं शङ्कामहे वरद संहतमब्जयुग्मं बिम्बस्तवायमदरः बिम्बनेन युक्तं सदा युवतिमानसदर्पणेषु बिम्बादरः कविभिरीश्वरवर्णये स्वं एतावतैव न तु तुच्छफलोपमाना विद्यामयेषु तव निःश्वसितेष्वपूर्णं विद्याविशेषमिव शिक्षितुमन्तरात्मान् वाण्याः सदा तव मुखाम्बुरेः वसन्त्याः कायप्रभेवलसति स्मितचन्द्रिका ते तापत्रयौषधवरस्य तव स्मितस्य निःश्वासमन्दमरुता निबुसीकृतस्य एते कडङ्गरचया इव विप्रकीर्णा जैवातृकस्य किरणा जगति भ्रमन्ति सिद्धौषधं जयति तेदररत्नपात्रे तापत्रयी झटिति मुञ्चति येन सिक्तं मन्ये तुषारकिरणं गुणलेशयोगात् अस्यैव वारिजविलोचन कल्कुपुञ्छम् आतन्वतामवयेषु गतागतानि युक्तात्मनां वरद यौवतचक्षुषां च विश्रान्ति भूर्विदुःकरप्रकरावदाता मन्दस्मितच्च वीर्यं तव मां पुनीतु निःश्वासमन्दमलया निलकन्दलेन निर्हारिणा बहुतरेण च सौरभेन नासापुटौ नलिनलोचन ते मनोज्ञौ मन्ये सदैव मधुमाधवयोर्निवासौ सञ्चारशालि तव निःश्वासिते समस्त वेदेति हासवपुषि द्विपशैलनाथ नाभि सरोरुह न वारुणमण्डले च मन्ये मधुव्रतकुलं मधुविद्ययोक्तं देहाद्वदन्ति जननं मुनयस्तिलानां देवेन्द्रवन्दचरणाम्बुजतावकीनां नारायणै तदुचितं प्रकटीकरोति नासाभिधानमिह दिव्यतिलप्रसूनं नेत्रे तव क्व भगवन् क्व च पुण्डरीकं ब्रूते तयोस्तदुपमानमतापि वेदः सर्वात् मनस्तव समाधिकभस्त्वलाभात् आकाशवत्स खलु सर्वगता त्वमाह साम्यभ्रमादिविनयेन समुन्नतस्य सव्यं तवाक्षि हरति श्रियमम्बुजस्य तस्यापि तां समधिकां तनुते यदन्यत् दाक्षिण्यमेव दनुजाहित तत्र मूलम्
पद्मानुरागजुषि लोहित शुक्लकृष्णाम् आसेदुषि प्रकृतिमादृतमीनरूपे श्रुत्यन्तभासिनि मदाबलशैलनाथ त्वल्लोचने त्वयि च भाति न मे विशेषः मुक्तप्रजापतिरयं मम दर्शनादि त्यन्त्यं विधातु मनसस्तव फालजाता धर्मां बुबिन्दुतिरेव किरीटमूल प्रत्युक्तमौक्तिकतत् सलतो विभाति राजन्त्यनर्गर्मणि सङ्गमये किरीटे राजीवलोचननीलमणिप्रवेकाः आज्ञाय गन्धमलिनस्तव कुन्तलानाम् अन्तःप्रवेष्टु मनसः परितो निलीनाः आपादमाचि कुरभारमशेषमङ्गम् आनन्दबृन्दलसितं सदृशामसीमम् अन्तर्मम स्फुरतु सन्ततमन्तरात्मन् अम्बोजलोचन तव श्रितहस्तिशैलं श्रीवरदराजस्तवं समाप्तम्।